Hello friends, ନମସ୍କାର। Welcome to my channel M Barsarani blog. କେମିତି ଅଛନ୍ତି? ମକର ସଂକ୍ରାନ୍ତି ଉପଲକ୍ଷେ ସମସ୍ତଙ୍କୁ ଶୁଭକାମନା ଅଭିନନ୍ଦନ। ଆଜି ମକର ସଂକ୍ରାନ୍ତି। ପ୍ରସାଦ ଅଛନ୍ତି, ଚାଲନ୍ତୁ ଯିବା ଜଗନ୍ନାଥ ମନ୍ଦିରକୁ। ଚାଲନ୍ତୁ ଯିବା, ବୁଲି ଆସିବା। ସବୁ ବୁଲିବା ପାଇଁ ଆସିଛି। ଦେଖନ୍ତୁ ଏଇଟା ହେଉଛି ବହୁତ ସୁନ୍ଦର ଜାଗା। ଆଗ୍ରେୟଂ ସର୍ବଦେବାନାଂ। ସେମିତି ନୁହେଁ, ଏଇମିତି। ଖାଇବୁ, ଖାଇବେ। स्वाहा व्यानाय स्वाहा, धनाय स्वाहा, धनाय स्वाहा, समराय स्वाहा, चन्द्रविद्यं स्वाहा। समाजतं गृहीत्वा इन्द्राय ध्यायेत्। इन्द्र सहस्रमयरन्तमदाभुभास मयूरावनाधीमाभरणाभिराम चार्यप्रणीतकृतकोटे विराजमान मुच्यतिकिरेते मनसं जगतेन्द्रमन्त्रैः चतुर्दशवजारूढ पुरन्दर प्राधिपतिस्पृहासत्या ब्रह्माभरणभूषित इन्द्र सुरपति श्रेष्ठ वज्रहस्त महाबल चक्रज्ञाधिपदेव तस्मै नमो नमः। इन्द्रादि दशदिक्पालेभ्यो नमः। বর্ধনী ঘটক পূজায়। ସବୁ।